श्रीमन्नारायणीयं दशकं 12 वराह अवतारः वराह अवतारम् श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। स्वायम्भुवो मनुरतो जनसर्गशीलो दृष्ट्वा महीमसमये सलिले निमग्नां स्रष्टारमापशरणं भवदङ्घ्रिसेवा तुष्टाशयं मुनिजनैः सह सत्यलोके कष्टं प्रजा सृजति मय्यवनिर्निमग्ना स्थानं सरोजभव कल्पय तत्प्रजानाम् इत्येवमेव कथितो मनुना स्वयंभूः अम्बोरुकाक्ष तव पादयुगं व्यचिन्तेत् हा हा विभो जलमहं न्यपिबं पुरस्तात् अद्यापि मज्जति मही किमहं करोमि इत्थं त्वदङ्घ्रियुगलं शरणं यतोऽस्य नासापुटात् समभवः शिशुकोलरूपी अङ्गुष्टमात्रवपुरुत्पतितः पुरस्तात् भूयोत कुम्भिसदृशः समजृम्भतास्त्वम् अभ्रे तथाविधमुदीक्ष्य भवन्तमुच्चैः विस्मेरतां विधिरगात् सहसोऽनुभिस्वैः कोऽसावचिन्त्य महिमा किटिरुत्थितो मे नासापुटात् किमु भवेत् अजितस्य माया इत्थं विचिन्तयति दातरि शैलमात्रः सद्यो भवन् किल जगर्जित घोरघोरं तं ते निनादमुपकर्ण्य जनस्तपस्ताः सत्यस्थिताश्च मुनयो नुणुवुर्भवन्तम् तत्स्तोत्रहर्षुलमनः परिणद्य भूयः तोयाशयं विपुलमूर्तिरवातरस्त्वम् ऊर्ध्वप्रसारि परिधूम्रविधूतरोमा प्रोक्षिप्तवाळधिरवाङ्मुख घोरगोणः तूर्णप्रदीर्णजलदः परिगूर्णदक्ष्णा स्तोत्रन्मुनीन् शिशिरयन्नवतेरितत्वम् अन्तर्जलं तदनुसङ्कुलनक्रचक्रं भ्राम्यत्तिमिङ्गिलकुलं कलुषोर्मिमालम् आविश्य भीषणरवेण रसातलस्तान् आकम्पयन् वसुमतीम् अगवेशयस्त्वं दृष्ट्वा तदैत्यहतकेन रसातलान्ते संवेशितां जटितिकूटकिटिर्विभो त्वम् आपातु काणविगणय्य सुरारिकेटान् दंष्ट्राङ्कुरेण वसुधामददासलीलम् अभ्युद्धरन्नथ धरां दशनाग्रलग्नम् उस्ताङ्कुराङ्कित इवादिकपीवरात्मा उद्धूतघोरसलिला जलधेरुदञ्चन् क्रीडावराहवपुरीश्वर पाहि रोगात् श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द।